आनन्दं भक्तिकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने उल्लङ्घ्य सिन्धोः सलिलं सलीलं यस्सोकवह्निं जनकात्मजाय आदाय तेनैव ददाहि लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। अस्य श्रीहनुमत्कवचस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः वीरहनुमान् देवता अनुष्टुप्छन्दः श्रीरामदूतप्रीत्यर्थे जिपे विनियोगः। ध्यानम् हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टफल्गुणः सखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपि